ब्रह्माच्युतशङ्कर प्रभृतिभिः देवैः सदा वन्दिता सा मां पातु सरस्वती भगवती निःशेषजाड्यापहा। सुप्रभातम प्रिय छात्राः, आंतर्जालीय ऑडियो वीडियो संस्कृत कालंसे सर्वेषां कृते सुस्वागतम् अभिनन्दनं च। छात्राः, भवन्तः जानन्ति संस्कृतं यावत् मधुरं तावत् चमत्कारम् इति। संस्कृत भाषा साहित्यं सुसमृद्धं ऋषि परम्परातः आरभ्य आधुनिक साहित्यं यावत् इयं धारा विविध रूपेण प्रभवति। कदाचित् मंत्ररूपेण, निबन्धरूपेण, गीतरूपेण, कदाचित् क्रीडारूपेण सर्वान् रञ्जयति, मोहयति च। अतः छात्राः, अद्य वयं सरस्वती संस्कृत भाषा सोपानं सप्तमश्रेण्याः चतुर्दशपाठः भाषा क्रीडा इति विषयस्य सम्यक्तया अभ्यासं करिष्यामः। अतः छात्राः, भवन्तः खातिकां पुस्तकं च उद्घाट्य सम्यक्तया सुचारुतया पश्यन्तु, शृण्वन्तु, लिखन्तु च। इदानीं छात्राः, वयं चतुर्दशपाठस्य भाषाक्रीडा इति विषयस्य कर्मपरिवर्तनम् इति विषये अभ्यासं करिष्यामः। बालकः विद्यालयं गच्छति। बालकः कुत्र गच्छति? बालकः विद्यालयं गच्छति। अर्थात बाळकटी विद्यालयकु जाउछि। बाळकटी केउठिकु जाउछि? बाळकटी विद्यालयकु जाउछि। विद्यालयं विद्यालयकु। तथैव छात्रः बहुवचने बालकाः विद्यालयं गच्छन्ति। बालकाः कुत्र गच्छन्ति? बालकाः विद्यालयं गच्छन्ति। अर्थात बालकमाने विद्यालयकु जाउछन्ति। बालकमाने केउठकु जाउछन्ति? बालकमाने विद्यालयकु जाउछन्ति। अर्थात विद्यालयं माने विद्यालयकु। तथैव छात्रः बालकः ग्रामं गच्छति। बालकः वनं गच्छति। बालकः गृहं गच्छति। बालकः नदीं गच्छति। बालकः तीर्थं गच्छति। बालकः सरोवरं गच्छति। अर्थात बालकः ग्रामं गच्छति। बालकटी गाँकु जाउछि। बालकः वनं गच्छति। बालकटी वनकु जाउछि। बालकः गृहं गच्छति। बालकटी घरकु जाउछि। बालकः नदीं गच्छति। बालकटी नदीकु जाउछि। बालकः तीर्थं गच्छति। बालकटी तीर्थ जाउछि। बालकः सरोवरं गच्छति। बालकटी पोखरीकु जाउछि। अर्थात ग्रामं ग्रामकु, वनं वनकु, गृहं गृहकु, नदीं नदीकु, तीर्थं तीर्थकु, सरोवरं सरोवरकु, अर्थात पोखरीकु। तथैव छात्रः बहुवचने बालकाः ग्रामं गच्छन्ति। बालकाः वनं गच्छन्ति। बालकाः गृहं गच्छन्ति। बालकाः नदीं गच्छन्ति। बालकाः तीर्थं गच्छन्ति। बालकाः सरोवरं गच्छन्ति। अर्थात बालकाः ग्रामं गच्छन्ति। बालकमाने ग्रामकु जाउछन्ति। बालकाः वनं गच्छन्ति। बालकमाने वनकु जाउछन्ति। बालकाः गृहं गच्छन्ति। बालकमाने
ଘରକୁ ଯାଉଛନ୍ତି। ବାଳକାः ନଦୀଂ ଗଚ୍ଛନ୍ତି। ବାଳକମାନେ ନଦୀକୁ ଯାଉଛନ୍ତି। ବାଳକାः ତୀର୍ଥଂ ଗଚ୍ଛନ୍ତି। ବାଳକମାନେ ତୀର୍ଥକୁ ଯାଉଛନ୍ତି। ବାଳକାः ସରୋବରଂ ଗଚ୍ଛନ୍ତି। ବାଳକମାନେ ସରୋବରକୁ ଯାଉଛନ୍ତି। ଏହିଭଳି ଭାବରେ ପ୍ରିୟ ଛାତ୍ରମାନେ ଆମେ ପ୍ରଥମ ପୁରୁଷର ଏକବଚନ ଓ ବହୁବଚନ ସହିତ କର୍ମ ପରିବର୍ତ୍ତନମ୍ ଅର୍ଥାତ୍ ଦ୍ୱିତୀୟ ବିଭକ୍ତିର ପ୍ରୟୋଗକୁ ଅଭ୍ୟାସ କଲେ, ଯଥା ବିଦ୍ୟାଳୟକୁ ଗ୍ରାମକୁ, ନଗରକୁ ବିଦ୍ୟାଳୟମ୍, ଗ୍ରାମମ୍ ନଗରମ୍। ଇଦାनीं ଛାତ୍ରः उत्तमपुरुषेण सह कर्मकारकः द्वितीयविभक्त्याः अभ्यासं करिष्यामः। यथा अहम अन्नं खादामि। ମୁଁ ଭାତ ଖାଉଛି। ବୟମ୍ ଅନ୍ନମ୍ ଖାଦାମः। ଆମ୍ଭେମାନେ ଭାତ ଖାଉଛୁ। ବର୍ତ୍ତମାନ ପ୍ରିୟ ଛାତ୍ରମାନେ उत्तम पुरुष एकवचन अहम शब्दर प्रयोग करिबा। यथा अहम भर्ज्यं खादामि, अहम फलं खादामि, अहम शाकं खादामि, अहम रोटिकां खादामि, अहम पायसं खादामि, अहम नारिकेलं खादामि, अहम रसगोलकं खादामि। अर्थात अहम भर्ज्यं खादामि। मु भज्जा खाऊछि। अहम फलं खादामि। मु फलकु खाऊछि। अहम शाकं खादामि। मु शाग खाऊछि। अहम रोटिकां खादामि। मु रुटी खाऊछि। अहम पायसं खादामि। मु खीरी खाऊछि। अहम नारिकेलं खादामि। मु नड़िया खाऊछि। अहम रसगोलकं खादामि। मु रसगोल्ला खाऊछि। इदानीं छात्रः उत्तम पुरुष बहुवचनं वयम् इत्यस्य अभ्यासं करिष्यामः। यथा वयं भर्ज्यं खादामः। आम्भेमाने भज्जा खाऊछु। वयं फलं खादामः। आम्भेमाने फलकु खाऊछु। वयं शाकं खादामः। आम्भेमाने शागकु खाऊछु। वयं रोटिकां खादामः। आम्भेमाने रुटी खाऊछु। वयं पायसं खादामः। आम्भेमाने खीरी खाऊछु। वयं नारिकेलं खादामः। आम्भेमाने नड़ियाकु खाऊछु। वयं रसगोलकं खादामः। आम्भेमाने रसगोल्लाकु खाऊछु। एहिभଳି ଭାବରେ ପ୍ରିୟ ଛାତ୍ରମାନେ ବର୍ତ୍ତମାନ ଆମେ उत्तम पुरुष बहुवचन वयम् अर्थात आम्भेमानेर अभ्यास कर्मकारक द्वितीय विभक्ति सहित कले। इदानीं छात्रः मध्यम पुरुषेण सह कर्मकारकः द्वितीय विभक्त्याः प्रयोगम् अभ्यासं करिष्यामः। यथा त्वं साहित्यं पठसि। तुमे साहित्य पढ़ुछ। जोयम साहित्यं पठथ। तुम्भे माने बा तुमे माने साहित्य पढ़ुछ। इदानीं छात्रः मध्यम पुरुषः एकवचनं त्वम् इत्यनेन सह कर्मकारकः द्वितीय विभक्त्याः प्रयोगं कुर्मः। यथा त्वं गणितं पठसि। तुमे गणित पढ़ुछ। त्वं संस्कृतं पठसि। तुमे संस्कृत पढ़ुछ। त्वं विज्ञानं पठसि। तुमे विज्ञान पढ़ुछ। त्वं भूगोलं पठसि। तुमे भूगोल पढ़ुछ। त्वं पुस्तकं पठसि।
ତୁମେ ବହି ପଢ଼ୁଛ। ତ୍ୱମ୍ ବ୍ୟାକରଣं ପଠସି, ତୁମେ ବ୍ୟାକରଣ ପଢ଼ୁଛ। ଇଦାनीम् अनेन प्रकारेण छात्रः मध्यमपुरुषः एकवचनं त्वम् इत्यनेन सह कर्मकारकः द्वितीयविभक्त्याः अभ्यासं कृतवन्तः। इदानीं छात्रः मध्यमपुरुष बहुवचनं यूयम् इत्यनेन सह कर्मकारकः द्वितीयविभक्त्याः प्रयोगं करिष्यामः। यथा यूयं गणितं पठथ, तुम्हेमाने गणित पढ़ुछ। यूयं संस्कृतं पठथ, तुम्हेमाने संस्कृत पढ़ुछ। यूयं विज्ञानं पठथ, तुम्हेमाने विज्ञान पढ़ुछ। यूयं भूगोलं पठथ, तुम्हेमाने भूगोल पढ़ुछ। यूयं पुस्तकं पठथ, तुम्हेमाने बही पढ़ुछ। यूयं व्याकरणं पठथ, तुम्हेमाने व्याकरण पढ़ुछ। अनेन प्रकारेण छात्रः मध्यमपुरुष बहुवचनं यूयम् इत्यनेन सह कर्मकारकः द्वितीयविभक्त्याः अभ्यासं कृतवन्तः। इदानीं छात्रः प्रथमपुरुष एकवचनस्य कर्मकारकेण सह वाक्यानि अभ्यासं करिष्यामः। यथा बालकः ग्रामं गच्छति, बालकटी गाँ को जाउछि। बालकः फलं खादति, बालकटी फल खाउछि। बालकः चित्रं नयति, बालकटी चित्र को नेउछि। बालकः गीतं गायति, बालकटी गीत गाउछि। बालकः नृत्यं करोति, बालकटी नृत्य करुछि। बालकः दूरदर्शनं पश्यति, बालकटी टेलिविजन देखुछि। तथैव छात्रः बालिका शिक्षकः कृषकः छात्रः सः इत्यादीनां प्रयोगः भविष्यति। यथा बालिका ग्रामं गच्छति, शिक्षकः ग्रामं गच्छति, कृषकः ग्रामं गच्छति, छात्रः ग्रामं गच्छति, सः ग्रामं गच्छति। अनेन प्रकारेण छात्रः वाक्यानि रचयामः। इदानीं छात्रः बहुवचनस्य वाक्यानि अभ्यासं करिष्यामः। यथा छात्रः मन्दिरं पश्यन्ति, छात्रमाने मन्दिर देखुछन्ति। छात्रः कटकं गच्छन्ति, छात्रमाने कटककु जाउछन्ति। छात्रः अन्नं खादन्ति, छात्रमाने भात खाउछन्ति। छात्रः मयूरं नयन्ति, छात्रमाने मयूरकु नेउछन्ति। छात्रः सेवां कुर्वन्ति, छात्रमाने सेवा करुछन्ति। तथैव छात्रः ताः कृषकाः बालकाः बालिकाः इत्यादीनां वाक्यानि भविष्यति। यथा ताः मन्दिरं पश्यन्ति, कृषकाः मन्दिरं पश्यन्ति, बालकाः मन्दिरं पश्यन्ति, बालिकाः मन्दिरं पश्यन्ति। एवं प्रकारेण अभ्यासं करिष्यामः। इदानीं छात्रः रिक्तपदस्य अभ्यासं करिष्यामः। रामः डेस् गच्छति, रामः विद्यालयं गच्छति। श्रमिकाः डेस् कुर्वन्ति, श्रमिकाः कार्यं कुर्वन्ति। आचार्यः डेस् पाठयति, आचार्यः गणितं पाठयति। सीता डेस् पिबति, सीता दुग्धं पिबति। पद्मिनी डेस् पश्यति, पद्मिनी नाटकं पश्यति। धेनुः डेस् खादति, धेनुः घासं खादति।
इदानीं छात्राः भवन्तः सरस्वती संस्कृत भाषा सोपानं पुस्तकस्य चतुरस्य पाठः भाषाक्रीडाम् इति विषयं सम्यक्तया सुचारुतया अभ्यासं कृतवन्तः इति मम पूर्णविश्वासः। अस्तु छात्राः, इदानीम् अहं तिष्ठामि। पुनर्मिलामः। धन्यवादः।